ओ, श्री श्रीमद् भगवत गीता अथ अध्याय धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युवत्सवः मामकाः पांडवाश सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं योढं दुर्योधनस्तदाम् आचार्यमुपसंगम्य राजावचनामव्री पश्यतां पाण्डुपुत्राणाम् आचार्य महती चूढ़ाण द्रुपदुत्रेण तव शिष्येन धीमता अत्र शुरा महेश्वासा भीमर्जुन सयुधी योधानो विराट द्रुप चेकितानः काशीराजश् वीर्यवाणिकुती भोजश् शरपुंगव युदा मनुष्य विक्रांत उत्तम वीर्यवाण सौभद्रद्रौपदेस महार अस्माक विशिष्टाधिजोत्तम नायका मम सैन्य संज्ञा तान्वीमित भर्णश कृप्श सीति जय अश्वत्थाकर्णश सारों में दतिष्ठते वचन अन्यच बहवशुरा मदर्ते चक्त जीविता नाना शस्त्र प्रहरना सर्वे युद्धविशारदा अपर्याप्तम् तदस्माकं बलं विश्माभिरक्षितम् भी

ततः श्वेतयुयुक्ते महती स्यन्दनी स्थितो माधवः पाण्डवश्चैव दिव्यशङ्खो प्रदद्वतु पाचजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खम् भीमकर्मावृपोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पको काशस्य परमेश्वासः शिखण्डी च महारतः दृष्ट दिम्बो विराटश्च सात्यकिश्चा पराजीतः द्रुपदो द्रुपदेयश्च सर्वशा पृथ्वी पते साउबद्रश्च महाभावः शंखनां दंभो धार्तराष्ट्रानां हृदयानि व्यदारय नवश्य पृथ्वीं चैव तुमुलो व्यनूनादयन् अथ व्यवस्थिदांष्ट वा भारतराष्ट्रां प्रतिध्वजः प्रवर्ते शस्तुसम्पादे धनुरुद्यम्य पाण्डवः रषिके शांतदा वाक्यं इगमाह महीपते अर्जुन वाचा सेनयोरुभयो मध्ये प्रथम स्थापय मेच्युत याव देखतानि रिक्षहं यो कैमल्या सह योद्धव्यम अस्म संयुदमी योस्तम वेक्ष्य हम ये त्रगता धारतराष्ट्रे दुर्बुद्धे युद्ध प्रिय चि संजय उच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयो मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थपश्यतान् समवेतान् कुरोनिति तत्रापश्यस्थितान् पार्थः पितृन तपितामह आचार्यं मातुला भ्रान्तु पुत्रां पौत्रां सखींस्तथा श्वशुरां सर्वानुबन्धो वहस्ता कृपया परयाविष्टो विषिदिन्दं भवं ग्रयि अर्जुन उवाच दृष्ट्वें स्वजनं कृष्ण विवत्सं समुपस्थितं सिदन्तीं मम गात्राणि मुखं च परिशुष्यति वेपयुष्य शरीरे मे रोमहर्षश्च जायते गाण्डिवं संसृते हस्तात् त्वक्त्वेव परिद्यहते न च भ्रमतीव च मे मनः निमित्तानां च पश्यामि विपरीतानि केशव अत्वा न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्येन गोविन्द किं भोगेर्जिवेतन वा येषा काङ्क्षितं राज्यं भोगा सुखानि च त युद्धे प्राणांस्त्यवादनानि च आचार्यः पितरः पुत्रा तथैव च पितामहः मातुलाः श्वशुराः पौत्रा शालाः सन्धिंस्तता एता नुमी हनोपी मधुसूदन राजस्य हेतु किं नो महीहत्य धातराष्ट्र का प्रीति साज्जनादन पापमेंवाश्रयदस्मा हत्वेन तानात तायनहां तस्मारावयम्हंतुं धारतराष्ट्रांस्वबांधवां स्वजनम ही कतम हत्वा सुखिनः शाम माधव यदप्पेते इन लोभोपहत लोभोपा कुलक्षकृतं दोषं मित्रदोहे च पातकम् कथं न ज्ञेयमस्मामि पापादस्मानि वतितुं कुलक्षकृतं दोषं प्रपश्य द्विजनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मासनातनः धर्मे कुलं कुल अधर्मो भी भविद्युत अधर्मा भीवा कृष्ण कुल स्त्रि स्त्रीषु दुष्टा सुष्णय जायते वर्णसंकरः संकरो नरकाय कुलघाण कुल पतंतीतरो दौशेरेतः कुकुलघाण वर्णशंकरकेक उच्चाद जातिर्धर्मा कुलधर्मा शाश्वतः उत्सन्नकुलधर्माणा मनुष्याणां जनार्दनयतं वासो भवति त्यक्नुशुश्रुम् अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतीकारम अशस्त्रम शस्त्र पानय धार्त राष्ट्र नेहन्यो तन्मे क्षेम परम भवे संजय उवाच एव मुक्तार्जुन संखे रथोपस्थ उपाविश विसृज्य शरं ॐ शोकसंविङ्गदिति श्रीमद्भगवद्गीतासु उपनिषत्स्तु ब्रह्मविद्यां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ श्रीकृष्णार्पणम to so...